వెల్కమ్ టు ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते हार्दिकं स्वागतं व्याहरामि। अहं डॉक्टर STK रंगाचार्युलु आंध्रदेशे राजमहेन्द्रनगरे संस्कृतपाठशालायां प्राचार्य पदवीं निरूह्य ततो निवृत्तोऽस्मि। अद्य तावत् सर्वतन्त्रस्वतन्त्रस्य वैयाकरणमूर्धन्यस्य भट्टोजिदीक्षितस्य वैयाकरणमतोन्मज्जननामिका कारिका ग्रन्थस्य व्याख्यानभूते कौण्डभट्टविरचिते भूषणसारे मुख्यान् अंशान् उद्दिश्य किञ्चित् प्रस्तौमि। तत्र आदौ शब्दनिष्ठाशक्तिः काल्पनिका वा आधुनिका वा उत अनादिर्वा इत्येवं विचारः। अंततः शब्दनिष्ठाशक्तिः अनादिरेव स्वाभाविकी च इति वैयाकरणानां सिद्धान्तः। तद्विषयं बोधकताशक्तिः प्रकृतिभागे वा अथवा प्रत्ययभागे वा इत्येवं संशये धातुभागे एव बोधकताशक्तिर्वर्तते मुनिवचन प्रामाण्यात् इति विषयम्। अनन्तरं नानृतं वदेत् इति श्रुतिर्वर्तते। सा च श्रुतिः केवलकर्तृत्वं वा अथवा पुरुषार्थत्वं वा अथवा कर्तुयुक्त पुरुषार्थत्वं वा इति मतत्रयं विचार्य अन्ततः कर्तुयुक्त पुरुषधर्मत्वमेव इति वैयाकरणानाम् आशयः इत्यंशं तथा मीमांसाशास्त्रे जमजिह्यमानो अनधिपुरुयात् मयि दक्षक्रतु इत्यधिकरणं वर्तते। वैयाकरणैः समासादिवृत्तौ विशिष्टशक्ति स्वीकृता समर्थपदविधिः इति सूत्रमनुसृत्य तादृशरीत्या विशिष्टशक्तिस्वीकारे जज्जभ्यमानो अनुपूर्यात् मयि दक्षक्रतु इति जज्जभानाधिकरणविरोधः प्रसज्यते इति मीमांसकैः शंका उद्भाविता। तादृशशंकायाः समाधानञ्च अद्य प्रस्तूयते। एतान् मुख्यान् अंशान् इदानीं प्रस्तौमि। प्रथमतः शब्दनिष्ठाशक्तिः अनादिर्वा काल्पनिका वा इत्येवं विचारः। वैयाकरणसिद्धान्ते बोधजनकत्वमेव शक्तिः। सा च शक्तिः अनादिः न काल्पनिका नाप्याधुनिका। अतएव अनादित्वेनैव स्वाभाविकी। न हि ईश्वरेच्छाशक्तिः नापि ईश्वरसंकेतश्च। उक्तं च भगवता वार्तिकारेण कात्यायन महर्षिणा सिद्धे शब्दार्थसंबंधे लोकतोऽर्थप्रयुक्ते शास्त्रेण धर्मनियमः यथा लौकिकवैदिकेषु इति।
तत्र शब्दः सिद्धः कुतः अनादित्वात् सिद्धः नाम नित्यः एवं अर्धस्य सिद्धः अनादित्वात् उभयोः सम्बन्धः नाम शब्दार्थयोः सम्बन्धः वाच्यवाचकभावात्मकः सोऽपि सम्बन्धः सिद्ध एव। अत्र सिद्धशब्दः नित्यपर्यायवाची इति व्याडमहर्षिकर्तृके लक्षश्लोकात्मके पाणिनिसूत्राणामुपरि सङ्ग्रहाख्ये व्याख्याने विस्तृततया विचार्य निर्णयः कृतः इति भगवता पतञ्जलिमहर्षिणा महाभाष्ये पशुपिशान्निके स्पष्टीकृतम्। इदानीं एतेन अवगम्यते प्रथमतः पाणिनिसूत्राणाम् उपरि लक्षश्लोकात्मकत्वेन व्याख्यानरूपः ग्रन्थः भगवता व्याडिमहर्षिणा व्यरची इति अवगम्यते। अस्तु वा इदानीं नोपलभ्यते महाभाष्यकाराणां काले तदुपलब्धिः वर्तते इति महाभाष्ये पशुपिशान्निके स्पष्टीकृतत्वात् तथा अवगम्यते। अतः शब्दः तस्य अर्थः तयोः सम्बन्धस्य सिद्धः इति सिद्धशब्दप्रयोगात् वार्तिककारैः शब्दस्य नित्यत्वम् अर्थस्य नित्यत्वं तयोः सम्बन्धस्य नित्यत्वं नाम त्रैकालिकत्वम् इति स्पष्टम् अवगम्यते। तदेव प्रतिपादितं च वाक्यपदीये भर्तृहरिणा इंद्रियाणां स्वविषयेषु अनादिर्योग्यता यथा अनादिः अर्थैः शब्दानां सम्बन्धः योग्यता तथा। भर्तृहरिकर्तृका स्वकीये वैयाकरणमतोन्मज्जने भट्टोजिदीक्षितेन उद्धृता। वस्तुतः अयं श्लोकः दीक्षितग्रन्थे वर्तते, परन्तु न दीक्षितकर्तृकत्वं तस्य श्लोकस्य। भर्तृहरिणा विरचितोऽयं श्लोकः तस्यैव भट्टोजिदीक्षितः स्वग्रन्थे जग्रन्थः। अत्र इन्द्रियशब्दः चक्षुरादि ज्ञान इंद्रियपरः न तो कर्मेन्द्रियपरः। इंद्रियविषये द्वैविध्यं वर्तते, कर्मेन्द्रियाणि ज्ञानेन्द्रियाणि इति। इंद्रियाणां इत्यत्र इन्द्रियशब्दः चक्षुरादिज्ञानेन्द्रियपरः न तो हस्तपादादि कर्मेन्द्रियपरः। चक्षुरादीनाम् इन्द्रियाणां रूपादि विषये पुरुष प्रयत्नापेक्षा ईश्वरेच्छानपेक्षा च ग्राहकता सिद्धा। वस्तु विषयक ज्ञान संपादने तत्र ईश्वरेच्छायाः अपेक्षा नास्ति, किन्तु चक्षुरादि इन्द्रियाणामेव अपेक्षा वर्तते। न हि यत्नेनापि रूपे रसविशेषः शक्यक्रियः तथा घटादिशब्दानामपि घटाद्यर्थविषये तादृशी बोधकता। गवार्धे घटशब्दनिवेशः नैव शक्यः। गौः इत्युक्तं चेत् शासनालाङ्गूलादि द्रव्यमेव बोध्यते, न तु जलाहरण उपयोगिभूतं घटं बोध्यते। तथा सति अशिष्टप्रयुक्तत्वात् असाधुरेव भवति। शब्दतत्व अनभिज्ञैः पंडितं मन्यैः जानपद सदृशैः लौकिकैः तथा प्रयुक्तत्वात्। तस्मात् चाक्षुषेषु घटादिषु यथा अनादिर्योग्यता
तदीय चाक्षुषादिकारणतया तथा शब्दानामपि अर्थैः सह तद्बोधकारणतैव योग्यता सैव शक्तिः। शब्दार्थयोः सम्बन्धः वाच्यवाचकभावापरपर्याया इत्युक्तौ सा च शक्तिः वर्तते इति तस्या एव शक्तेः योग्यता इति च व्यवहारः इति भर्तृहरिकर्तृकश्लोकात् अवगम्यते। तस्मात् शब्दे बोधकतारूपा नाम प्रकृत्यात्मके शब्दे प्रत्ययात्मके शब्दे च समस्ते असमस्ते च पदे शक्तिः अनादिः स्वाभाविकी च। सा च शक्तिः कुत्र वर्तते? प्रकृतिभागे वा उत प्रत्ययभागे वा इत्येवं शङ्कायां वैयाकरणसिद्धान्ते बोधकतारूपा शक्तिः धातुभागे एव वर्तते। अतएव भावना धातुवाच्येव। एवं स्थिते आख्यातं भावनाविषयक बोधजनकम् इति शक्तिज्ञानमतां मीमांसकानाम् आख्यातादपि भावनाबोधदर्शनात् भावनायाम् आख्यातस्य बोधकतारूपा शक्तिः अस्ति इति स्पष्टमवगम्यते। एवं विप्रतिपत्तौ विमृश्य पक्षप्रतिपक्षाभ्याम् अर्थावधारणौ निर्णयः इति न्यायसूत्रमनुसृत्य प्रमाणपुरस्सरं भावना धातुवाच्येव इत्यंशे निर्णयः प्रतिपादयितव्यः। तथा प्रतिपिपादयशा दीक्षितेन इयं भर्तृहरिकारिका अस्मिन् वैयाकरणमतोन्मज्जने निबद्धा। सा च कारिका भेद्यभेदक संबंध उपाधि भेद निबंधनम् साधुत्वं तदभावेपि बोधोनेह निवार्यते। भेद्यं नाम विशेष्यं, भेदकं नाम विशेषणं। भेद्यभेदकयोः सम्बन्धः तस्य यो भेदः तन्निबन्धनं साधुत्वम् इति श्लोकस्य अन्वयः। तत्र भेद्यं नाम विशेष्यम् इत्युक्तम्। भिद्यते इतरेण व्यावर्त्यते इति भेद्यम्। भिदेः कर्मणि ण्यत् प्रत्यये भेद्यम् इति भवति, विशेष्यम् इति अर्थः। भेदकं भिनत्ति इतरस्माद् व्यावर्तयति इति भेदकं विशेषणम् इत्यर्थः। विशेषणम् इतर वस्तुभ्यः व्यावर्तयति। अयं घटः नीलवर्णः न तु रक्तवर्णः न वा पीतवर्णः। अयं च देवदत्त एव न यज्ञदत्तः इत्येवं विधया विशेषणं व्यावर्तकं भवति, इतरवस्तुभ्यः व्यावर्तकं भवति। तादृशविशेषणविशेष्ययोः सम्बन्धः विशेषणविशेष्यभावः इत्युच्यते। तस्य यो भेदः सम्बन्धविशेषः समवायादिः। घटादिशब्दानां घटत्वादिः प्रवृत्तिनिमित्तं तदेव भेदकम् इत्यभिधीयते। तदाश्रयीभूतं यद्घटादि तदेव भेद्यं। तयोः घटघटत्वयोः यो विशेषणविशेष्यभावः स एव सम्बन्धोपाधिः। यतो हि घटम् इत्युच्यमाने तद् घटत्वं प्रकारतया भासते। घटे विशेष्यत्वं घटत्वे विशेषणत्वं च। एवञ्च तत्र विशेषणविशेष्यभावः सम्बन्धोपाधिः।
स एव इतरव्यावर्तकः समवायसम्बन्धेन घटत्वविशिष्टघटनिरूपितबोधकत्वमेव घटशब्दे वर्तते न तु करशादिशब्देषु। एवं तथैव घटत्वविशिष्टबोधकत्वं न वा पटत्वविशिष्टबोधकत्वं तथा च यस्मिन् विशेष्ये विशेष्यतया भासमाने घटादौ यादृशविशेषणान्विते यादृश आनुपूर्व्याः सूत्रवार्तिकभाष्यकाराद्यन्यतमेन साधुत्वम् उक्तं तत्र स शब्दः साधुः अन्यत्र असाधुरेव। अतएव दन्त्यसकारमध्ये अश्वशब्दः दरिद्रे साधुः। अश्वे नाम घोटके असाधुरेव। केवल सकारशकारयोः भेदः तत्र वर्तते। सकारमात्रोच्चारणे धनरहितः इत्यर्थः आयाति। शकारोच्चारणे नाम अश्व इत्युच्चारणे घोटकार्थो बोध्यते। अतः दन्त्यसकारमध्यः अश्वशब्दः धनरहिते साधु अश्वादिषु असाधुरेव। एवं तालव्यमध्यः अश्वशब्दः घोटके इत्यर्थे साधुः दरिद्रे असाधुरेव। अत्र च मृजिप्रसंगे मार्जिः साधुः इत्यादि वृद्धिसंज्ञासूत्रस्य भाष्यं प्रमाणम्। एतेन किम् अवगम्यते? न केवलं शब्दनिर्णायकमिदं पाणिनीयं किन्तु अर्थनिर्णायकञ्च शास्त्रं पाणिनीयम् इत्यवगम्यते। वेदोपवर्णितं तदेवोपवर्णितं भर्तृहरिणा साधुत्वज्ञानविषया सैषा व्याकरणस्मृतिरिति स्पष्टम् अवगम्यते। अतः साधुशब्देभ्य एव बोधोत्पत्त्यङ्गीकारेण शक्तेः साधुशब्दमात्रवृत्तितया शक्तत्वमेव साधुत्वम् इति ज्ञायते। साधुत्वनिर्णयस्य व्याकरणस्मृत्यधीनतया शक्तिनिर्णयोऽपि व्याकरणस्मृत्यधीन एव। यस्मिन्नर्थे यस्य शब्दस्य या शक्तिः तदर्थबोधो जायते। अतः शक्तिनिर्णयः व्याकरणस्मृत्यधीन एव। साधुत्वविषये अवच्छेदकतया कल्प्यमानधर्मस्य शक्तित्वमिति व्याकरणाधिकरणे मीमांसकैः उक्तमेव। अनादिवाचकत्वमेव साधुत्वं तद्विपर्यासस्य असाधुत्वमिति मीमांसकैः स्पष्टीकृतं व्याकरणाधिकरणे। तेपि नित्यशब्दवादिनः। अतः व्याकरणस्मृतेः शक्तिर्नायकत्वं निष्प्रत्युः। तेन आख्यातस्य भावनावाच्यत्वे असाधुत्वं स्पष्टमेव। व्याकरणेन आख्यातस्य लक्कर्मणि भावे च कर्मकेभ्यः इति भगवतः पाणिनेर्वचनेन धर्मबोधकत्वे एव साधुत्व अनुशासनात्तु भावनायाम् आख्यातस्य असाधुत्वं निश्चप्रचम्। हर्षवचनं सर्वदा प्रमाणम्। तदपेक्षया युक्तेः प्राधान्यं नास्ति। युक्त्यपेक्षया उक्तेः नाम महातपस्सम्पन्नानां
महर्षीणां वचनं सर्वदा प्रमाणभूतं सर्वेषामपि न केवलं साधुत्वमात्रतात्पर्यकं किन्तु अर्थव्यवस्थापकं च ऋषिवचनं तदेव लक्रमणिच भावे च कर्मकेभ्यः इति स्मृतिवचनम् अतएव पदसमयज्ञानार्थं व्याकरणम् इति न्यायभाष्ये वात्स्यायन पंडितेन स्पष्टतया उक्तमेव। एवं स्थिते भावना आख्यातवाच्य इति मीमांसकानामाशयः। न हि तथा भावना धातुवाच्येव इति वैयाकरणानामाशयः। तदा शाब्दबोधभेदः प्रसज्यते। तथा सति नानृतं वदेत् इति अनृतवदननिषेध बोधक श्रुतिविरोधः प्रसज्यते वा न वा इत्येवं विचारः कर्तव्यः। कर्मणद्वितीया इति भगवतः पाणिनेरनुशासनेन कर्मार्थे एव द्वितीयायाः साधुत्वम्। एवं चतुर्थी संप्रदाने इत्यानुशासनबलेन संप्रदानार्थे एव चतुर्थ्याः साधुत्वम् आयाति, न तु अपादानार्थे अथवा अन्येष्वपि अर्थेषु। तादृश अनुशासनम् अनादृत्य व्यत्ययेन तृतीयाधिकरणे तेषाम् असाधुत्वमेव। तथा नानृतं वदेति श्रुतिनियमोल्लङ्घनेन अनृतवदनजनितदोषः अवश्यं प्रसज्यते तेषाम्। शब्दार्थभेदेन सत्यं द्विविधं। तत्र यथैव अर्धसत्यं यथावस्थितार्थकथनरूपं धर्माय, तथा शब्दसत्यमपि यथावस्थित अविप्लुतशब्दोच्चारणरूपं धर्माय साधकं भवति। यथा च अन्यथावस्थितस्य अन्यथावचनरूपं अर्थान्वतं प्रत्यवायं जनयत्येव। तया अन्यरूपे वाचके सति अन्यरूपोच्चारणं शब्दान् तमपि प्रत्यवायं जनयत्येवेति मीमांसाशास्त्रे एव निर्णीतम्। यद्यविज्ञाते भूर्भुवस्वाहा इत्याहवनीये जुहोतीति श्रौतं प्रायश्चित्तं विहितं प्रत्यवाय दोष साधनभूततया अपाकरणाय। तदकरणे यागस्य वैगुण्यं स्यात्। एवञ्च अर्वाचीन नैयायिक मीमांसकानां व्याकरणस्मृतिविरुद्धे अर्थे पचति इत्यादि प्रयुञ्जानानां प्रत्यवायः यागवैगुण्यञ्च दुर्वारमेव। कुतः व्याकरणस्मृतिवचनविरुद्धे अर्थे तेषाम् असाधुत्वात्। एवञ्च भूवादयो धातवः क्रियावचनो धातुः भाववचनो धातुः कस्य धात्वर्थः क्रिया उपसर्गाच्छन्दस्य धात्वर्थे इत्यादि सूत्र वार्तिक भाष्य वचनैः भावनावाचित्वं धातोरेव इति महर्षिभिः निर्धारितम्। तथैव लक्कर्मणि च भावे च कर्मकेभ्यः इति सूत्रं प्रधाने कर्तरिलादयः विधीयन्ते।
तिङ्भ्याम् एकं द्रव्यम् अभिधीयते सुपां कर्मादयोऽप्यर्थः संख्या चैव तथा तिङ्गाम् इत्यादि सूत्रवार्तिक भाष्ये कर्त्रादेः धर्मिणः आख्यातवाच्यतायाः कण्ठतः प्रतिपादितत्वेन तिङ्गां भावनावाच्यत्व स्वीकारे न केवलम् असाधुत्वरूपो दोषः अपि तु ऋषिवचनविरोधश्च नव्यनैयायिकानां मीमांसकानां दुर्वार एव इति निश्चप्रचम्। एतावता प्रबन्धेन किम् आयाति, किम् अवगम्यते, भावना न धातुवाच्य किन्तु आख्यातवाच्येव इति मीमांसकमते। व्यापारः न धात्वर्थः कृतिरेव आख्यातार्थः इति नैयायिकमते च। नानृतं वदेति श्रुतिविरोधात् प्रत्यवायः प्रसज्यते इत्यवगम्यते। नानृतं वदेत् इत्ययम् अनृतवदनिषेधः ज्योतिष्ठोमप्रकरणे पठितः। अनृतवदननिषेधस्य कर्तृत्वं वा उत पुरुषार्थत्वं वा इति संशये मीमांसाशास्त्रे विचारः प्रस्तुतः कर्तृधिकरणे। कर्तृत्वं नाम कर्तोः अंगभूतत्वं। क्रतौ वैदिककर्मानुष्ठानं यथाशास्त्रम् अनुष्ठेयम् तथा अनृतवदननिषेधश्च अवश्यं परिपालनीय एव। अतः क्रतौ अपभाषणे नाम अनृतवदने कर्तोः वैगुण्यापत्तिः। अतः यज्ञगताः ऋत्विजादयः सर्वे अनृतं न वदन्ति। पुरुषार्थत्वम् इत्युच्यते चेत् तस्य निषेधस्य कर्तङ्गत्वाभावात् अनृतभाषणेपि कर्तोः वैगुण्यं नास्तीति वैगुण्यं नापद्यते इति स च निषेधः यज्ञगतेन न परिपाल्येत। मीमांसाशास्त्रे एवं संदेहे एवं व्यवस्था कृता भगवता जैमिनिना। श्रुतिलिङ्गवाक्यप्रकरणस्थानसमाख्यानां समवाये पारदौर्बल्यम् अर्धविप्रकर्षात् इत्युक्तं भगवता। विधि मंत्र नामधेय निषेध अर्थवादात्मको हि वेदः तस्यैव श्रुतिरिति प्रसिद्धिः। श्रुतिर्नाम निरपेक्षोरवः सा च श्रुतिः विधात्री अभिधात्री विनियोक्त्री च इति त्रिविधा। पुनः सा च विनियोक्त्री विभक्तिरूपा समानाभिधान रूपा एकवद रूपा च इति त्रिविधा। एवं स्थिते नानृतं वदेदिति निषेधस्य कर्तृत्वमेव न पुरुषार्थत्वम् इति कर्तृधिकरणे जैमिनीयैः मीमांसकैः सिद्धान्तितम्। यदि पुरुषार्थत्वं तर्हि क्रतौ अपभाषणे क्रतुवैगुण्य निवारणार्थ प्रायश्चित्त अनुष्ठानादि सकल याज्ञिक
मीमांसादि शिष्टाचार विरोधः आपद्येत। अतः न पुरुषार्थत्वं किन्तु कर्तव्यत्वमेव इति वक्तव्यम्। एवं स्थिते भावना धात्वर्थः एव न तु आख्यातार्थः। आख्यातार्थस्तु कर्तृकर्मसंख्याकालाः इति वैयाकरणमतरीत्या आख्यातरूपशब्देन कर्तुः उपस्थितत्वात् पुरुषार्थत्वमेव नानृतं वदेति अनृतवदनस्य। नानृतवदननिषेधस्य दर्शपूर्णमासप्रकरणे पठितत्वात् श्रुतिलिङ्गवाक्यप्रकरणस्थानसमाख्यानां समवाये पौरुदौर्बल्यम् अर्थविप्रकर्षाति जैमिनिसूत्रमनुसृत्य प्रकरणात् श्रुतेः बलवत्वात् अनृतवदनस्य पुरुषार्थत्वमेव स्यात् न तु कर्तव्यत्वं वैयाकरणमतरीत्या। मीमांसकमते तु आख्यातरूपश्रुत्या भावना आख्यातार्थी इति खलु सिद्धान्तः। अतः आख्यातरूपश्रुत्या उपस्थिता भावना कर्ता तु भावनया आक्षिप्यते इति क्रियारूपा या कर्तुः तदर्थत्वम् अनृतवदननिषेधस्य नाम कर्तव्यत्वं सिद्ध्यति न पुरुषार्थत्वम्। तथा च क्रतुवैगुण्यवारणाय सकलयाज्ञकमीमांसकप्रायश्चित्ताचाररूपो व्यवहारः सार्थको भवति न तस्य नैरर्थक्यम्। अतः भावना वाचकत्वमेव तिबादीनाम् आस्थेयं न तु कर्तृकर्मादिवाचकत्वम् इत्येवं मीमांसकानाम् आशयः। परन्तु वैयाकरणैः एवं सिद्धान्तितं नानृतं वदेति श्रुतिः कर्तृयुक्तपुरुषार्थत्वमेव न कर्तव्यत्वं नापि पुरुषार्थत्वं। यतोहि भावना धात्वर्थः कर्ता आख्यातार्थः इति शाब्दिकमते कर्तव्यत्वं न सिद्ध्यति इति मीमांसकैरुद्भावितः दोषः सर्वदा दोषाभास एव। यतोहि फलव्यापारयोर्धातुः आश्रियेतु तिङस्मृतः फले प्रधानं व्यापारः तिङर्थस्तु विशेषणम् इति वैयाकरणसिद्धान्तरीत्या धात्वर्थभावनाया एव प्राधान्यं। तिङर्थकर्तुः अप्राधान्यमेव। अतः धात्वर्थव्यापाररूपभावनायां गुणत्वम् आपन्नः आख्यातवाच्यः कर्ता नानृतं वदेति अनृतवदननिषेधस्य स्वाङ्गत्वेन केवलकर्तव्यत्वेन गृहीतुं समर्थो भवति। भावना तु विशेष्यत्वेन प्रधानं तन्निषेधं गृहीतुमपि समर्थो भवति। विशेष्य एव अंगत्वस्य न्याय्यत्वात्। विशेषणे अंगसंबंधे प्राधान्यम् अप्राधान्यं च इति विरुद्धद्वयम् आपद्येत। अतएव सोमेन यजेत इत्यत्र सोमस्य यागे करणत्वेन अन्वयः निराकृतः। सोमसाध्येन यागेन इति मीमांसकैः स्पष्टीकृतम्। वस्तुतः श्रुतिप्रकरणयोः
అంగత్వ గ్రాహకత్వ సంభవే ఏవ శృతిరేవ గ్రాహికా కుతః బలీయస్త్వాత్ న ప్రకరణం కుతః దుర్బలత్వాత్ ఇది వక్తుం పార్యతే. ప్రకృతే శృతిప్రకరణయోः తాదృశవైరుధ్యం అత్ర నాస్తి. ప్రమాణయోः విరోధే ఏవ జైమిన్యుక్తరీత్యా శృతిలింగవాక్య ప్రకరణ స్థాన సమాఖ్యానాం పారదౌర్బల్యం అర్ధవిప్రకర్షాత్తు ఇత్యేవం రీత్యా బలాబల చింత తాదృశ విరోధస్య అత్ర అభావాత్ న కేవలం కర్తృత్వం నాపి పురుషార్థత్వం కింటు కర్తృయుక్త పురుషధర్మత్వం ఇది వక్తుం న్యాయం. అతః న కేవలం కర్తృత్వం నాపి పురుషార్థత్వం కింటు కర్తృయుక్త పురుషార్థత్వమేవేతి వైయాకరణానాం ఆశయః. యద్యపి నానృతం వదేదిత్యస్య కర్తృయుక్త పురుషధర్మత్వే యజమానస్య ప్రాధాన్యాత్ ప్రధానభూతకర్త యజమానేనైవ వర్జ్యం స్యాత్. కర్తృత్వే ప్రతిషేధ్యస్య వర్జనీయతయా కర్తృ అనపేక్షత్వేన యజ్ఞప్రవృత్తేన యజమానేన ఋత్విగ్భిశ్చ వర్జనం సిద్ధ్యతి. ఇది విశేషः వర్తతే. తథాపి నానృతమితి నిషేధస్య కేవలకర్తృత్వేపి తత్పరిపాలనం కర్తృగతపురుషైరేవ కార్యం. నహి సంభవతి క్రియారూపేణ అచేతనేన కర్తృరూపేణ నానృతం వదేతి నిషేధపరిపాలనం. అతః కేవల కర్తృత్వవాదినామపి పురుషద్వారైవ నిషేధస్య పరిపాలనం అస్య ఆవశ్యకత్వేన కర్తృయుక్తపురుషధర్మత్వవాదేపి తదవిశిష్టమేవ. భేదో నాస్తి ఖలు. తస్మాత్ శృత్యాదీనాం పరస్పర విరోధే ఏవ బలాబల విచారः. ప్రకృతే శృతిప్రకరణయోः విరోధాభావాత్ నైవ తద్విచారస్య ఆవశ్యకత. అతః శృతిప్రకరణాభ్యాం కర్తృయుక్త పురుషార్థత్వమేవ నిషేధస్య సిద్ధ్యతి. ఏతావతా వైయాకరణమతే నానృతం వదేతి శృతివిరోధः పరిహృతः. ఇదానీం జంజభ్యమానో అనుబ్రూయాత్ మయ్యదక్షక్రతో ఇది జంజభమానాధికరణ విరోధः ప్రసజ్యతే ఇది మీమాంసకైః యా ఉద్భావితా శంకా తస్యాः సమాధానం ప్రస్తౌమి. నానృతం వదేతి నిషేధస్య కర్తృయుక్త పురుషార్థత్వే జంజుజ్యమానాధికరణ సిద్ధాంత ఏవ దృష్టాంతః. తత్ర దర్శపూర్ణమాసయోః ఏవం శ్రూయతే జంజభ్యమానో బ్రూయాత్ మయ్యదక్షక్రతు ఇది. జంజభ్యమానः పునః పునః జృంభాన్ కుర్వాణः ఇత్యర్థः. జభధాతోః యగంతాత్ కర్తరిశానచ్ ప్రత్యయः. తత్ర ఏవం సంశయः ప్రస్తుతः మీమాంసాశాస్త్రే. కిమేతన్మాత్రవచనం శుద్ధపురుషధర్మः ఉత కర్తృయుక్తపురుషసంస్కారः నామ కర్తోరేవ అంగమితి. తత్ర వాక్యాత్ మాత్రవచనస్య పురుషార్థత్వం వాచ్యం ప్రకరణాత్ కర్తృత్వం వాచ్యం. వాక్యాత్ ప్రకరణం దుర్బలం. శృతిలింగవాక్య ప్రకరణ స్థాన సమాఖ్య ఇత్యుక్తత్వాత్ తాదృశనియమమనుసృత్య. అతః అస్య పురుషార్థమేవేతి అహీనవతు పురుషధర్మः తదర్థత్వాత్ ఇది జైమినేः పూర్వపక్షసూత్రం వర్తతే. ప్రకరణాద్ వాక్యస్య బలవత్వమితి పూర్వపక్షస్య బీజం.
प्रकरणादिशेषाद्वा तदयुक्तस्य तत्संस्कारो द्रव्यवतु इति तत्रैव सिद्धान्तसूत्रं भगवता जैमिनिनाकारी। सत्विरोधे श्रुत्यादीनां बलाबलविचारः प्रकृते वाक्यप्रकरणयोः अविरोधात् बलाबलविचारस्य अवकाशाभावेन वाक्यप्रकरणाभ्यां मैदक्षक्रतु इति मन्त्रवचनस्य कर्तृयुक्तपुरुषधर्मत्वमेव न केवलं कर्तृत्वं। तस्मात् जन्यभ्यमानाधिकरणवतु नानृतं वदेदित्यत्रापि श्रुतिप्रकरणयोः विरोधाभावात् बलाबलविचारस्य अवकाशाभावेन कर्तृयुक्तपुरुषार्थत्वमेव स्वीकार्यमिति न्याय्यं वैयाकरणानां मतं। यद्यपि मीमांसकमते भावना आख्यातार्थत्वेन तादृशभावनाबोधे आख्यातान्तस्य असाधुत्वात् ततः शाब्दबोधो न स्यात्। यतोहि साधुशब्दानामेव वाचकत्वम् इति चेत् न तथा न शङ्क्यम् असाधुशब्देभ्योऽपि लोके शाब्दबोधोदयात्। अव्युत्पन्नस्य बालकस्य साधुशब्देभ्योऽपि शाब्दबोधो न जायते खलु। व्युत्पन्नस्य तु असाधुशब्दादिपि लोके शाब्दबोधः प्रसिद्धः। अतः साधुत्वज्ञानं न शाब्दबोधे कारणं भवितुमर्हति। घटः कर्मत्वम् आनयनं कृतिः इत्यनेन विपरीतव्युत्पन्नानामपि घटकर्मकानयनानुकूलाकृतिरिति शाब्दबोधो जायते एव। तस्मात् शाब्दबोधे न साधुत्वज्ञानं हेतुः भवति। अतः मीमांसकमते भावनायाः आख्यातार्थत्वम् अस्तु पाणिन्यादिमुनित्रयवचनमनुसृत्य तु भावना धात्वर्थ एव कर्ता आख्यातार्थैव न हि अत्र जैमिनेः वचनविरोधः प्रसज्यते। एतावत्पर्यन्तं प्रस्तुते भूषणसारग्रन्थे अयमत्र धात्वर्थप्रकरणस्य सारांशः। एकविंशतिसङ्ख्याकारिकाभिः सर्वतन्त्रस्वतन्त्रेण भट्टोजिदीक्षितेन तद्व्याख्यानकारेण कौण्डभट्टेन च इदं प्रकरणं निबद्धं। दीक्षितग्रन्थे प्रथमा कारिका भट्टोजिदीक्षितस्य प्रतिज्ञापरा, अनन्तरकारिका त्रयं फलव्यापारो धात्वर्थो आश्रयः आख्यातार्थः धात्वर्थमुख्यविशेषक एव शाब्दबोधः तिङर्थः विशेषणमेव इति मुनुत्र्यबोधितो वैयाकरणसिद्धान्तं प्रतिबोधयन्ति। अनन्तरकारिकात्रयं कृतिरेव वाच्या लाघवात् न व्यापारः गौरवादिति नैयायिकमतम्। अनन्तरं कारिताबोधकदिकादीनामेव भावना वाच्या तदतिरिक्त लडाद्यन्तस्थले प्रकृतिभागे प्रत्ययभागे वा यत्किञ्चिद्रूपापि भावना भावनावाच्यैव न। यत्र लिङ्गोत्तव्यत्प्रत्ययाः श्रूयन्ते तत्रैव भावनायाः प्रतीतिरस्ति। भावनावाच्यत्वेपि प्रकृतिभागे आख्यातार्थत्वे आक्षेपात् संसर्गमर्यादया वा भावना प्रतीयति इति प्राभाकरमतं निराकृत्य व्यापारस्य वाच्यत्वं मात्रं प्रतिपादयति। अनन्तरं कारिकाचतुष्टयं फलं धात्वर्थः व्यापारप्रत्ययार्थः इति
मंडनमिश्राणां मतनिराकरणेन व्यापारस्यापि धात्वाच्चित्तं सप्रमाणं प्रतिपादितं च एवं जानात्यादेः केवलव्यापारवाचित्वमिति सर्वनैयायिकमतं च सप्रमाणं निरस्तं निराकृतं च। अनन्तरदशकारिकाः असत्त्वभूतभावनायाः धात्वाच्चित्तस्वीकारे मीमांसकैरुद्भावितान् दोषान् दूरीकुरुः। अंततः भावना धात्वर्थ एव न आख्यातार्थः, कर्ता आख्यातार्थ एव इति मुनित्रयसिद्धान्तं संस्थाप्य विशदीकृत्य अप्रामाणिकं मुनित्रयविरुद्धं च नव्यमीमांसकमतं निराकृत्य च शाब्दिकमतमेव न्याय्यमिति सर्वतन्त्रस्वतन्त्रः श्री भट्टोजीदीक्षितमहोदयः वैयाकरणमतोन्मज्जन नामक कारिकाग्रन्थे एवं रीत्या प्रतिपादयामास इति।